ॐ श्री गणेशाय नमः। अथ श्री सरस्वती स्तोत्रम् ध्यानम्। ॐ सरस्वत्यै च विद्महे वागर्थायै च धीमहि तन्नो वाणी प्रचोदयात्। नमस्तुभ्यं वरे देवी वीणा पुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोस्तुते। ऐं बीजपूजिते देवी वीणा संगीतमूर्तिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोस्तुते। वाग्देवीं स्वरमाधुर्यां संगीतकवितावरां वीणा पुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं। वीणासंयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवागवर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं। रागतालगतस्थाम्बां लयलास्यसुवाचिकां कवितोल्लोलां च वाणीं वन्दे सरस्वतीं। शारदां स्वरसामोदां रागदां वरदां वरां वर्षस्वरविद्यां च वाणीं वन्दे सरस्वतीं। श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं। हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं। संसारतापशाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं। त्यागराजसुवाक्संस्थां शिष्यापुष्पारुक्तिस्थिरां सङ्गीतसुस्वरां वाणीं व्राह्मीं वन्दे सरस्वतीं। सरस्वत्यर्पणं स्तोत्रं सरस्वत्याकृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं। मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम्। नमस्तुभ्यं वरे देवी वीणा पुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोस्तुते। ऐं बीजपूजिते देवी वीणा संगीतमूर्तिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोस्तुते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणा पुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं।
वीणासंयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवागवर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतस्थाम्बां लयलास्यसुवाचिकां कवितोल्लोलां च वाणीं वन्दे सरस्वतीं शारदां स्वरसामोदां रागदां वरदां वरां वर्षस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पासनासन्नां श्वेतमुच्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्संस्थां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं व्राह्मीं वन्दे सरस्वतीं सरस्वत्यर्पणं स्तोत्रं सरस्वत्याकृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलं नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तुते ऐं बीजपूजिते देवी वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तुते वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं वीणासंयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवागवर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतस्थाम्बां लयलास्यसुवाचिकां कवितोल्लोलां च वाणीं वन्दे सरस्वतीं शारदां स्वरसामोदां रागदां वरदां वरां वर्षस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पासनासन्नां
श्वेतमुच्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्संस्थां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं सरस्वत्यर्पणं स्तोत्रं सरस्वत्याकृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम् नमस्तुभ्यं वरे देवी वीणा पुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तुते ऐं बीजपूजिते देवी वीणा सङ्गीतमूर्तिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तुते वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं वीणासंयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीस्नृत्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतस्थाम्बां लयलास्यसुवाचिकां कवितोल्लोलां च वाणीं वन्दे सरस्वतीं शारदां सरसावोदां रागदां वरदां वरां वर्षस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पासनासन्नां श्वेतमुच्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्संस्थां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं सरस्वत्यर्पणं स्तोत्रं सरस्वत्याकृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम् नमस्तुभ्यं वरे देवी वीणा पुस्तकधारिणी
विद्यासम्पत्तिदेवाणि सरस्वती नमोऽस्तुते। ऐं बीजपूजिते देवी वीणासङ्गीतमूर्तिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तुते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं। वीणासंयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवागवर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं। रागतालगतस्थाम्बां लयलास्यसुवाचिकां कवितोल्लोलां च वाणीं वन्दे सरस्वतीं। शारदां स्वरसामोदां रागदां वरदां वरां वर्षस्वरविद्यां च वाणीं वन्दे सरस्वतीं। श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं। हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं। संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं। त्यागराजसुवाक्संस्थां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं व्राह्मीं वन्दे सरस्वतीं। सरस्वत्यर्पणं स्तोत्रं सरस्वत्याकृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं। मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम्। नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणि सरस्वती नमोऽस्तुते। ऐं बीजपूजिते देवी वीणासङ्गीतमूर्तिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तुते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं। वीणासंयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां
वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवागवर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतस्थाम्बां लयलास्यसुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं शारदां स्वरसामोदां रागदां वरदां वरां वर्षस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पासनासन्नां श्वेतमुच्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्संस्थां शिष्यापुष्पारुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं सरस्वत्यर्पणं स्तोत्रं सरस्वत्याकृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलं नमस्तुभ्यं वरे देवी वीणा पुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तुते ऐं बीजपूजिते देवी वीणासङ्गीतमूर्तिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तुते वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं वीणासंयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवागवर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतस्थाम्बां लयलास्यसुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं शारदां स्वरसामोदां रागदां वरदां वरां वर्षस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पासनासन्नां श्वेतमुच्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापसाम्यां च संसारदुःखमोचिनीं
सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्संस्थां शिष्या पुष्पानुक्तिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं सरस्वत्यर्पणं स्तोत्रं सरस्वत्याकृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम् नमस्तुभ्यं वरे देवी वीणा पुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तुते ऐं बीजपूजिते देवी वीणा सङ्गीतमूर्तिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तुते वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं वीणासंयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवाग्वर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतस्थाम्बां लयलास्यसुवाचिकां कवितोल्लोलां च वाणीं वन्दे सरस्वतीं शारदां स्वरसामोदां रागदां वरदां वरां वर्षस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पासनासन्नां श्वेतमुच्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्संस्थां शिष्या पुष्पानुक्तिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं सरस्वत्यर्पणं स्तोत्रं सरस्वत्याकृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम् नमस्तुभ्यं वरे देवी वीणा पुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तुते ऐं बीजपूजिते देवी वीणा सङ्गीतमूर्तिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तुते वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां
वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं वीणासंयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवागवर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतस्थाम्बां लयलास्यसुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं शारदां स्वरसामोदां रागदां वरदां वरां वर्षस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पासनासन्नां श्वेतमुच्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्संस्थां शिष्यापुष्पारुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं सरस्वत्यर्पणं स्तोत्रं सरस्वत्याकृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम् नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तुते ऐं बीजपूजिते देवी वीणासङ्गीतमूर्तिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तुते वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं वीणासंयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवागवर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतस्थाम्बां लयलास्यसुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं
शारदां स्वरसामोदां रागदां वरदां वरां वर्षेश्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पासनासन्नां श्वेतमूर्त्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्संस्थां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं व्राह्मीं वन्दे सरस्वतीं सरस्वत्यर्पणं स्तोत्रं सरस्वत्याकृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलं नमस्तुभ्यं वरे देवी वीणा पुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तुते ऐं बीजपूजिते देवी वीणा सङ्गीतमोदिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तुते वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं वीणासंयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवागवर्षां वाक्शब्दलयवासिनीं श्लोकशैलीस्नत्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतस्थाम्बां लयलास्यसुवाचिकां कवितोल्लोलां च वाणीं वन्दे सरस्वतीं शारदां स्वरसामोदां रागदां वरदां वरां वर्षेश्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पासनासन्नां श्वेतमूर्त्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्संस्थां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं व्राह्मीं वन्दे सरस्वतीं सरस्वत्यर्पणं स्तोत्रं सरस्वत्याकृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च
सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम् नमस्तुभ्यं वरे देवी वीणा पुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तुते ऐं बीजपूजिते देवी वीणा सङ्गीतमूर्तिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तुते वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं वीणासंयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवागवर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतस्थाम्बां लयलास्यसुवाचिकां कवितोल्लोलां च वाणीं वन्दे सरस्वतीं शारदां स्वरसामोदां रागदां वरदां वरां वर्षस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पासनासन्नां श्वेतमुच्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्संस्थां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं व्राह्मीं वन्दे सरस्वतीं सरस्वत्यर्पणं स्तोत्रं सरस्वत्याकृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम् नमस्तुभ्यं वरे देवी वीणा पुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तुते ऐं बीजपूजिते देवी वीणा सङ्गीतमूर्तिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तुते वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं वीणासंयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां
ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवागवर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतस्थाम्बां लयलास्यसुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं शारदां सरसावोदां रागदां वरदां वरां वर्षस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्संस्थां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं सरस्वत्यर्पणं स्तोत्रं सरस्वत्याकृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलं नमस्तुभ्यं वरे देवी वीणा पुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तुते ऐं बीजपूजिते देवी वीणा संगीतमूर्तिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तुते वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं वीणासंयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवागवर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतस्थाम्बां लयलास्यसुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं शारदां सरसावोदां रागदां वरदां वरां वर्षस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां
वाणीं वन्दे सरस्वतीं संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्संस्थां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं सरस्वत्यर्पणं स्तोत्रं सरस्वत्याकृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम् नमस्तुभ्यं वरे देवी वीणा पुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तुते ऐं बीजपूजिते देवी वीणा सङ्गीतमूर्तिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तुते वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं वीणासंयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवागवर्षां वाक्शब्दलयवासिनीं श्लोकशैलीस्नृत्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतस्थाम्बां लयलास्यसुवाचिकां कवितोल्लोलां च वाणीं वन्दे सरस्वतीं शारदां सरसामोदां रागदां वरदां वरां वर्षस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्संस्थां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं सरस्वत्यर्पणं स्तोत्रं सरस्वत्याकृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम् नमस्तुभ्यं वरे देवी वीणा पुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तुते ऐं बीजपूजिते देवी वीणा सङ्गीतमूर्तिते
ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तुते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं। वीणासंयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवागवर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं। रागतालगतस्थाम्बां लयलास्यसुवाचिकां कवितोल्लोलां च वाणीं वन्दे सरस्वतीं। शारदां स्वरसामोदां रागदां वरदां वरां वर्षस्वरविद्यां च वाणीं वन्दे सरस्वतीं। श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं। हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं। संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं। त्यागराजसुवाक्संस्थां शिष्यापुष्पारुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं। सरस्वत्यर्पणं स्तोत्रं सरस्वत्याकृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं। मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम्। नमस्तुभ्यं वरे देवी वीणापुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तुते। ऐं बीजपूजिते देवी वीणासङ्गीतमोदिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तुते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं। वीणासंयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवागवर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं
वाणीं वन्दे सरस्वतीं रागतालगतस्थाम्बां लयलास्यसुवाचिकां कवितोल्लोलां च वाणीं वन्दे सरस्वतीं शारदां सरसावोदां रागदां वरदां वरां वर्षस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्संस्थां शिष्यापुष्पानुक्तिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं सरस्वत्यर्पणं स्तोत्रं सरस्वत्याकृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलं नमस्तुभ्यं वरे देवी वीणा पुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तुते ऐं बीजपूजिते देवी वीणा संगीतमूर्तिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तुते वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं वीणासंयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवागवर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतस्थाम्बां लयलास्यसुवाचिकां कवितोल्लोलां च वाणीं वन्दे सरस्वतीं शारदां सरसावोदां रागदां वरदां वरां वर्षस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्संस्थां शिष्यापुष्पानुक्तिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं
सरस्वत्यर्पणं स्तोत्रं सरस्वत्याकृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम् नमस्तुभ्यं वरे देवी वीणा पुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तुते। ऐं बीजपूजिते देवी वीणा सङ्गीतमूर्तिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तुते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं। वीणासंयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं। ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं। वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं। गङ्गाप्रवाहवागवर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं। रागतालगतस्थाम्बां लयलास्यसुवाचिकां कवितोल्लोलां च वाणीं वन्दे सरस्वतीं। शारदां स्वरसामोदां रागदां वरदां वरां वर्षस्वरविद्यां च वाणीं वन्दे सरस्वतीं। श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं। हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं। संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं। त्यागराजसुवाक्संस्थां शिष्यापुष्पालुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं। सरस्वत्यर्पणं स्तोत्रं सरस्वत्याकृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम्। नमस्तुभ्यं वरे देवी वीणा पुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तुते। ऐं बीजपूजिते देवी वीणा सङ्गीतमूर्तिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तुते। वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं। वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं।
वीणासंयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवागवर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतस्थाम्बां लयलास्यसुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं शारदां सरसामोदां रागदां वरदां वरां वर्षस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पासनासन्नां श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापसाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्संस्थां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं सरस्वत्यर्पणं स्तोत्रं सरस्वत्याकृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलं नमस्तुभ्यं वरे देवी वीणा पुस्तकधारिणी विद्यासम्पत्तिदेवाणी सरस्वती नमोऽस्तुते ऐं बीजपूजिते देवी वीणा सङ्गीतमूर्तिते ज्ञानमोक्षकविस्फूर्ते सरस्वती नमोऽस्तुते वाग्देवीं स्वरमाधुर्यां सङ्गीतकवितावरां वीणापुस्तकसंवासां वाणीं वन्दे सरस्वतीं वीणागानप्रवीणां च विद्याकूटविलासिनीं गानमाधुर्यवाचं च वाणीं वन्दे सरस्वतीं वीणासंयुक्तकण्ठां च वीणाभेदमृदुस्वरां वीणासुस्वरसानन्दां वाणीं वन्दे सरस्वतीं ज्ञानमोक्षप्रदात्रीं च ज्ञानिसज्जनवल्लभां ज्ञानसद्गुरुरूपां च वाणीं वन्दे सरस्वतीं वागर्थपुष्टिसंयुक्तां वाग्वर्णवर्णमालिकां वाक्सम्पत्सम्प्रदात्रीं च वाणीं वन्दे सरस्वतीं गङ्गाप्रवाहवागवर्षां वाक्शब्दलयवासिनीं श्लोकशैलीसुनृत्यां श्रीं वाणीं वन्दे सरस्वतीं रागतालगतस्थाम्बां लयलास्यसुवाचिकां कवितोल्लोललोलां च वाणीं वन्दे सरस्वतीं शारदां सरसामोदां रागदां वरदां वरां वर्षस्वरविद्यां च वाणीं वन्दे सरस्वतीं श्वेतपुष्पासनासन्नां
श्वेतमुत्यस्मिताननां श्वेतवस्त्रसुभूषां च वाणीं वन्दे सरस्वतीं हिमश्वेतालयां श्वेतां हिमशृङ्गविकासिनीं हिमश्वेतासरां गङ्गां वाणीं वन्दे सरस्वतीं संसारतापशाम्यां च संसारदुःखमोचिनीं सङ्गीतसत्सुखावाहां स्तुत्यां वन्दे सरस्वतीं त्यागराजसुवाक्संस्थां शिष्यापुष्पानुतिस्थिरां सङ्गीतसुस्वरां वाणीं ब्राह्मीं वन्दे सरस्वतीं सरस्वत्यर्पणं स्तोत्रं सरस्वत्याकृपोद्भवं सरस्वत्यर्चनं श्रेष्ठं सरस्वत्याः कृपावहं मङ्गलं मातृकायै च सरस्वत्यै सुमङ्गलं वाण्यै सङ्गीतवाण्यै च गीर्वाण्यै शुभमङ्गलम्।